हरि वो। कविं कवीनामुपश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिश्चेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दुष्टवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं रथं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः तं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रध्येते तं भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरो गणादीं पूर्वमुच्चार्य वर्णादीं स्तदनन्तरम् अनुस्वारः परतरः अर्ध्येन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् राजसन्धानम् संहृताः सन्धिः सैषा गणेशविद्या गणकऋषिः निसर्गायत्रे छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च षष्ठ्याथो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः।
निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः जलाय नमः जललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवस्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्मादिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राच्यस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तेः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्देः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् वज्रनखाय विद्महे दीक्षितघ्रष्टाय धीमहि तन्नो नारसीगुम्ह प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे राधीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दक्ष प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्व प्रचोदयात् साईरामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमः नित्यम् विश्वम् नारायणगुम् हरिम् विश्वमेवेदम् पुरुषत्वद्विश्वपदेपदे पदम् विश्वस्यात्मेश्वरगम् शाश्वतगम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् नारायणम् नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरम् ब्रह्मतत्त्वम् नारायणपरः नारायणपरो ध्यानम् नारायणपरः यश्च किञ्चित् जगत्सर्वम् दृश्यते श्रूयते विव अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविकम् समुद्रयन्तम् विश्वशम्भवम् आत्मघोषप्रदेशाकम् हृदयम् व्याप्यवामकम्
अदो निश्चावितस्यान्तेनाभ्यामुपरितिष्ठते कालमालाकुलम् भाति विश्वस्यायतनम् महत् अन्ततकम् जलाभिस्थलम् प्रत्यागोढनन्यपम् अस्यान्ते सुदरकम् दोक्षम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महारग्निर्विश्वार्थिर्विश्वतो मुखः सोऽग्रभग्विवदन् दुष्टन्नाहारमिदरकविः हिर्यगोर्धमदस्याहीरश्मयस्तथा सन्धावयधिस्वन्देहमापाततलमस्तकः अस्य मध्ये वण्यजगाणीयोऽर्ध्वाभिवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः एवार्षोकमत्तन्वे भेदाभाः स्वत्यणो मम अस्याः शिखाया मध्ये परमात्मा व्यवस्थितः तद्ब्रह्म स शिवः स हरिश्चन्द्र करः परमश्वरान् हृदयम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णमङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् जातवेदसे सुनवामसो ममराति यतो निवेदः सनः परिषदति दुर्गानि विश्वानावेव सुन्दरिताग्ने आमग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेष्ठाम् दुर्गाम् देवीकुम् शरणमहम् प्रपद्ये सुतरसरसे नमः अग्ने त्वम् वारयानुभ्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वाः रोश्च पृथिवी बहुलान् उर्वी भवातोकायतनिजाययो विश्वाणिनो दुर्गः जातवेदस्सिन्धन्ननामादुरितादिवर्जी अग्ने त्रिमन्मनसा गृणाणोः अस्माकम् बोध्यविदातनूनाम् हृतराजितकम् सहमानमुग्रमग्निकम् हेमकरमात्सदस्तात् सनः परिषदुर्गानि विश्वासामध्येवो अद्युरिताध्यग्ने रत्नोशिखमेढ्योद्वरेषुधनाचहोदानभ्यच्छदस्ये वाञ्छाग्नेर्धर्मम् विप्रयस्वास्मभ्यम् जतो भगवायुधस्व गोभिर्जुष्टमहिजो निषिक्त्वम् तवेन्द्रविष्णोरनुसञ्चरेम आगस्य वृष्टमविसम्बधानो वैष्णवेम् लोकयमादयन्त आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् मेधा देवी जुषमाणा नागात् विश्वासी भद्रा सुमनस्य माना तया जुष्टानुगमाना दुरुक्तान् बृहद्वरेम विदते सुमेराः तया जुष्टर्भवति देवित्वया ब्रह्मा जलश्रे ऋतुत्वया तया जुष्टच्छत्रम् विन्दते वसुदानो जुषत्वद्रविणो न मेदे मेधा महीन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना दत्ताम् पुष्करसुरा अप्सरासु जया मेधा गन्धर्वेषु धेन्मनः मेधा सरस्वते सा माम् मेधासुरभिर्जुषतागुस्वाहा आमाम् मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशगम्याम् ओर्जस्वते मयसा बिन्वमाना सा माम् मेधासु प्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो ददातु मयि मेधाम् मयि प्रजाम् मयि इन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो व्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि अन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण नागम् निहितम् गुहायाम् विभ्राजतेत यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगा यतयः शुद्धसत्त्वा हे ब्रह्मलोके धूमरान्तकाले परामृता परिमुच्यन्ते सर्वे राघ्रम् विभावम् परमेश्वभूतम् यत्पुण्डरीकम् पुरमध्यसघ्रस्तम् तत्रापि दग्रम् गगनम् विशोघस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठिता तस्य प्रकृतिरस्य परस्य महेश्वर ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यमोदो वैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः यादेषु शिवतमा शिवम् बभूवधे धनो शिवाशरव्यायातपदयानो रुद्रमृणय याते
रुद्रशिवा तनूरघोरा पापकारिणी तयानस्तनुभासन्तमया गिरिशन्ताविचाकशी या विशुं गिरिशन्तास्ते विभर्षस्तवे शिवां गिरिध्रतां कुर्माहिगुंसे पुरुषं जगत् हेवेणवचसाद्भागिरिजाच्छावदामसि यथारः सर्वमिज्जगदयक्ष्मघुं समना असत् अध्यवोचतति भक्ता प्रथमो देव्यो विषये अहीगुश्च सर्वान् जम्बयन् सर्वाच्चयादु धान्या असौ व्यस्ताम्रो अरुणौत बभ्रस्तु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वै जागुं हेडहीमे असौव्यो वदर्पधिनीरघ्रीभो विलोहितः उदैनं गोपादृशन्नदृशन्नदहार्या उदैनं विश्वाभूतानि दृष्टो मृणयादिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय वीणुजे अहो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः प्रमुञ्चदन्वदस्तमुभयोराग्नियोर्जाम् यास्य देहस्तैषवः पराता बकवो वप अवदत्यतनुस्वगुं सहस्राक्षसदेशदे हे शल्याणान्नगाशिवो नः सुमना भव विच्छिन्दनर्कवर्धिनो विशल्यो बाणभागं मुत हरेशन्नस्येषव आभुरस्य निषङ्गति याजे हे धर्मे दुष्टमहस्ते बभूवधे धनुः त्वयास्मान् विश्वसस्वमयक्ष्मया परिभुज नमस्ते अस्तायुधायाना तथाय धृष्णवे भवाभ्यामुदधे नमो बाहुभ्यां तमदन्वने परिधे तन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो युस्तभारे अस्मन्निहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय तरुणाय च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च वेन्याय च नमः सिकथ्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे पशश्च मे द्रविणं च मे हिन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे मृदुश्च मे श्रीरं च मे लयश्च मृतं च मे यक्ष्मं च मे रामयश्च मे धीवादुश्च मे दीर्घायुध्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुधिनं च मे ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रभावापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद यो मामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आभोवाग्निरायतनम् आयतनवान् भवति एवं भेद
वायोरायतनम् वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवम् भेद योपामायतनम् वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपद आयतनम् वेद आयतनवान् भवति आपो वा मुष्यतपद आयतनम् आयतनवान् भवति एवम् वेद योपामायतनम् वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमद आयतनम् वेद आयतनवान् भवति आपो वै चन्द्रमद आयतनम् आयतनवान् भवति एवम् भेद अपामायतनम् वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवम् वेद योपामायतनम् वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनम् वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवम् भेद योपामायतनम् वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनम् वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवम् वेद योऽप्सु नाभम् प्रतिष्ठिताम् वेद प्रत्येव तिष्ठति राजाय प्रसन्यताय नमो वयम् वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देवनारायणोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वता ईश्वर अपराधसहस्राणि क्रियन्ते हर्निशम् मया तासूयमिति मामत्वा क्षमस्वता ईश्वर अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वर हरिः ओम् तत्तत्त्वै सा ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम्
शंकर देवा शंकर देवा शंकर देवा शिव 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 शिवाय नमो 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 नमः शिवाय शिवाय नमो नमः शिवाय शिवाय नमो नमः शिवाय शिवाय राधे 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 गोविंदा राधे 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 गोविंदा राधे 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 गोविंदा राधे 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 गोविंदा राधे गोविंदा राधे गोविंदा राधे गोविंदा राधे गोविंदा राधे गोविंदा
शिवाय नमः शिव शिवाय नमः ओम नमः शिवाय शिवाय नमः शिव शिवाय नमः शिवाय नमः ओम नमः शिवाय शिवाय नमः ओम नमः शिवाय नमो नमः शिवाय नमो नमः शिवाय नमः शिव शिवाय नमः शिव शिवाय नमो नमः शिवाय नमः शिव शिवाय नमः शिव शिवाय नमो नमः शिवाय नमः शिव शिवाय नमः शिवाय नमः शिव शिवाय नमः शिवाय नमः शिव शिवाय नमः शिवाय
कृष्ण भजो मुरली गोविंद भजो
सुखिनो भवन्तु। शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।